ओम श्री गुरुभ्यो नमः। हरिः ओम। इमां धियं सप्तशे एष्णीं पिताना ऋतप्रजातां बृहतीमविन्दत तुरेयं स्विज्जनयद्विश्वजन्यो यास्या उक्थमिन्द्रा आयशंसन्न ऋतं शंसन्तरुजुदेध्या आनादिवस्पुत्रासो असुरस्य वीराः विप्रं पदमङ्गेरसो दधाना यज्ञस्याधामा प्रथमं मानन्ता हंसैरेवा सखीभिर्वावदद्भिरश्मान्मया आनेनः नाभ्यस्यन्न बृहस्पतिरभिकनिक्रदद्गा उत प्रास्तौ दुच्चा विद्वान् अगायत अवोद्वाभ्यां पर एकयागागुहा तिष्ठन्तेरनृतस्यासेतौ बृहस्पतिस्तमासे ज्योतिरिच्छन्नुदुस्रा आकर्विः तिस्र आवाह विभिद्या पुरं शयथेमपाचें निस्त्रीणि साकमुदधेराकृन्तत बृहस्पतिरुषसं सूर्यं गामर्गं वेवेदस्तनयन्निवाद्योः इन्द्रो बलं रक्षेतारं दुघानां करेणे एवापि च कर्तारवेण स्वेदा आञ्जिभिराशिरामिच्छमानो रोदयत्पाणिमागा आमुष्णात स एं सत्येभिः सखेभिः शुचद्भिर्गोधाय संविधानासैरादर्दः ब्रह्माणस्पतिर्वृषाभिर्वराहैर्घर्मस्वे देभिर्द्रवेणं व्यानट ते सत्ये नामनसा गोपतिङ्गा एजानासा इषणयन्तधेभिः बृहस्पतिर्मिथो अवद्यपेभिरुदुश्रिया असृजत स्वयुग्भिः तं वर्धयन्तो मतिभिः शिवाभिः सिंहमिवानादतं सधस्थे बृहस्पतिं वृषणं शूरासातौ भरे भरे अनुमदेमजिष्णुं यदा वाजामसानद्विश्वरोपमाद्यामरुक्षादुत्तराणि सद्मा बृहस्पतिं वृषणं वर्धयन्तो नानासन्तो बिभ्रतो ज्योतिरासा सत्यामाशिषं कृणुतावयोधैकीरिं चिध्यवाथा स्वेभिरेवैः पश्चामृधो अपाभवन्तो विश्वास्तद्रोदसे शृणुतं विश्वमिन्वे इन्द्रो मह्नामहतो अर्णवस्य विमूर्धनामभिनद्दर्बुदस्य अहन्न हेमरेणात्सप्तसिन्धो ॐ देवैर्द्या वा पृथिवी प्रावतन्नः अभिप्रगोपतिङ्गिरेन्द्रमर्च यथा अवेदे सूनुं सत्यस्य सत्पतिम् आहराय ससृज्रेरे रोषे रधे बर्हिषे यत्राभिसन्नवामहे इन्द्रा आयागावा आशरन्दुदुह्रे वज्रिणे मधो यत्से एमुपह्वरे विदत उद्यद्ब्रध्नस्य विष्टपं गृहमिन्द्रश्चागन्वाहे मध्वः पेत्वा स चेवहेत्रिः सप्तसख्युः पदे अर्चता प्रार्चता प्रिया मेधासो अर्चता अर्चन्तु पुत्रका उत पुरन्न धृष्मर्चता अवास्वराते गद्गरो गोधापरे स निष्वणत पिङ्गापरे च निष्कददिन्द्राय ब्रह्मोद्यतम् आयत्पतन्त्येन्यः सुदुघा अनापस्फुरः
अपस्फुरं गृभायत सोमामिन्द्राय पातवे अपादिन्द्रो अपादग्निर्विश्वे देवा अमत्सता वरुण इदिहः यत्तमापो अभ्यानोषतवत्सं संशिश्वरेरिव सुदेवो असि वरुणा यस्य ते सप्तसिन्धवः अनुक्षरन्ति काकुदं सूर्यं सुषीरामेव यो व्यतेन्द्रफाणयत्सु युक्तान् उपादाशुषे तक्वो नेता तदिद्वपूर्वमायो अमुच्यता अतिदोषग्र ओहता इन्द्रो विश्वा अतिद्विषाः भिनत्कनेन ओदनं पच्यमानं परो गिरा अर्भको न कुमारकोऽधितिष्ठन्नवं रथम् सपक्षन्महेशं मृगं पित्रे मात्रे विभुक्रतुम् आतोषोषिप्रदं पते रथं तिष्ठा हिरण्ययम् अधाद्युक्षं स चेवहि सहस्रापादमरोषं स्वस्ति कामनेहसम् तङ्घे मित्थानमस्विना उपास्वराजमासते अर्थञ्चिदस्य सुधेतं यदेतव आवर्तयन्ति दावने अनुप्रत्नस्यौकाशः प्रियमेधास एषां पूर्वामनुप्रयातिं वृत्तबर्हिषो हितप्रायस आशता यो राजा आचर्षणेनाञ्याता रथेभिरध्रेगुः विश्वा आसान्तरोताप्लुतानाञ्ज्येष्ठो यो वृत्राः कृणे इन्द्रन्तं शुम्भपुरुहन्मन्नवसे यस्य द्वितावे धर्तरे हस्ता आय वज्रः प्रतिधायि दर्शतो महो दिवेन सूर्याः न क्लिष्टं कर्मणा न सद्यश्चकार सदा वृधम् इन्द्रन्न यज्ञैर्विश्वगोऽर्ता मृग्भा समदृष्टं दृष्ट्मो ओजसम् अषाढमुग्रं पृतनासु सासहिं यस्मिन् महीरो रुद्रयाः सन्धेन भोजायमाने अनो न वृद्या वक्ष्यामो अनो नवुः यद्या वा इन्द्रते शतं शतं भूमिरुतस्युः नत्वा आवज्रिं सहस्रं सूर्या अनो न जातमष्टारोदसे आपप्राथमहेना वृष्ण्या आवृषन् विश्वा आशविष्ठाशवासा अस्मान् आवमघवन् गोमतिव्रजे वज्रिं चित्राभिरोतिभिः उत्वा आमन्दन्तो स्तोमा कृणुष्व राधो अद्रिवः अवब्रह्माद्विषो ओजहे पदापणीन्द्रराधसो निबाधस्व महान् आसे न हि त्वा कश्चन प्रते त्वमेषिषे सुतानामिन्द्रात्वमसुतानां त्वं राजा जनानाम् ईङ्खयन्तेरपस्युवा इन्द्रं जातमुपा आसते भोजानासः वीर्यम् त्वमिन्द्रबलदधे सहसो जात ओजसः त्वं वृषन् वृषेदसे त्वमिन्द्रासि वृत्राः व्या आन्तरिक्षमतिरः उद्यामस्तब्धा ओजसा त्वमिन्द्रसजोषसमर्कं बिभर्षि बाह्वोः वज्रं शिशा न ओजसा त्वमिन्द्राभिभूरसे विश्वा जातान्योजसा स विश्वा भुवा अभवः आयात्विन्द्रस्वपतिर्मदा आयायो धर्मणा तो जानस्तु विश्वान् प्रत्वक्षाणो अतिविश्वासः आंस्यपारेण महता वृष्ण्येन
सुष्ठामारतः सुयमाहरे एते मिम्यक्षा वज्रो नृपते गभस्तौ शीभं राजन् सुपथाया आह्यर्वाङ्वर्धा आमते पपुषो वृष्ण्या आने येन्द्राबाहो नृपतिं वज्राबाहुमुग्रमुग्रासस्तवेषा स एनं प्रत्वक्षसंवृषभं सत्यशुष्मामेमा स्मुत्रा सधमादो वहन्तो ये वापतिं द्रोणासाचं स चेतसमूर्जस्कम्भं धरुणा आवृषायसे ओजः कृष्वा सङ्गृभाया त्वे अप्यसो यथा आके नीपाना आमिनो वृधे गमन्नस्मे वसून्याहि शंसेशं स्वाशिषं भरमाया आहि सोमिनाः त्वमीशिषे सास्मिन्नासत्सि बर्हिष्या नाधृष्या तवा पात्रा धर्मणा पृथक् प्रायन् प्रथमा देवहूतायो कृण्वतः श्रवस्या निदुष्टरा न येषे कुर्यज्ञयान्नावमारुहमीर्मैव तेऽन्यविशन्त केपायः एवैवापागपरे सन्तु दूढ्यो अश्वा येषां दुर्युजा आयुयुज्रे इत्था ये प्रागुपरे सन्ति दावने पुरूणि यत्र वयुनानि भोजना गिरीन्द्रज्रान् रेजमानान् अधारयद्यौः क्रन्ददन्तरिक्षाणि कोपयत समेचेनेधिषणे विष्कभायते वृष्णः पीत्वा मदा उक्थानि शंसते इमं बिभर्मे सुकृतन्ते अङ्कुशं येन रुजासे मघवञ्छफारुजाः अस्मिन् सुते सवने अस्त्वोक्यं सुत इष्टौ मघवन् बोध्या भगः गोभिष्टरे मामतिं दुरे वाञ्जवे एनाक्षुधं पुरुहूता विश्वाम् वयं राजाभिः प्रथमाधनान्यस्माके एन वृजने एना जयेम बृहस्पतिर्नः परे पातु पश्चादुतोत्तरस्मादधारादघायोः इन्द्रः पुरस्तादुतमध्यातो नः सखा सखिभ्यो वरेवः कृणोतु त्रिकद्रुकेषु महेशो यवा आशिरन्तु वेशुष्मस्त्रुपत्सो मामपि बद्विष्णुना सुतं यथा वाशत स एं ममादामहि कर्म कर्तवे महामुरुं सैनं सश्चद्देवो देवं सत्यमिन्द्रं सत्य इन्दोः प्रोष्वस्मै पुरोरथमिन्द्रा आयशूषमर्चता अभीके चिदुलोकाकृत्सङ्गे समत्सु वृत्राः अस्माकं बोधि चोदेता नभन्तामन्यकेशा आञ्जाका अधीधन्वासो त्वं सिन्धून्रवा असृजो धराचो अहन्नहिम् अशत्रुरिन्द्रजज्ञिषे विश्वं पुष्यसे वार्यन्तं त्वापरेष्वजामहे नभन्तामन्यकेशा आञ्जाका अधीधन्वासो विशु विश्वा अरातयोर्यो न शन्तनो धियाः अस्ता आसे शत्रवे वधन्यो न इन्द्राजिघांसति याते एरातिर्ददिर्वसो नभन्तामन्यकेशा आञ्जाका अधीधन्वासो तीव्रस्याभिवायसो अस्य पाहि सर्वरथा विहरे इह मुञ्च इन्द्रामात्वा यजमानासो अन्ये निरेरमन्तुभ्यमेमे सुतासाः तुभ्यं सुतास्तुभ्यमोऽसोत्वा आसस्त्वाङ्गिरश्वात्र्या आह्वयन्ते
इन्द्रेदमद्य सवनञ्जुषाणो विश्वस्य विद्वान् इह पाहि सोमम् य उषता मनसा सोममस्मै सर्वहृदा देवकामः सुनोते नगा इन्द्रस्तस्य परा ददाति प्रशस्तमिच्चारोमस्मै कृणोते अनुस्पष्टो भवत्येषो अस्यायो अस्मै रेवान्न सुनोति सोमम् निररत्नौ मघवातं दधाति ब्रह्माद्विषो हन्त्यनानुदिष्टः अश्वायन्तो गव्यन्तो वाजयन्तो हवामहे त्वोपागन्तवाओ आभूषन्तस्ते सुमतौ नवायां वयमिन्द्रत्वा शुनं हुवेम मुञ्चामि त्वा हविषा जीवनायकमज्ञातयक्ष्मादुतराजयक्ष्मात् ग्राहिर्जग्राह यद्येतदेनन्तस्या इन्द्राग्निप्रमुक्तमेनं यदीक्षितायुर्यदि वापरे एतो यदि मृत्योरन्ति कन्नीत एव तमाहरामि निर्ऋतेरुपस्थादस्पार्शमेनं शतशारदाय सहस्राक्षेण शतवीर्येण शतायुषा हविषाः अर्षमेनम् इन्द्रो यथैनं शरदो न यात्यते विश्वस्य दुरितस्य पारं शतञ्जे एव शरदो वर्धमानः शतं हेमन्ताञ्छतमो वसन्तान् शतन्ता इन्द्रो अग्निः सवेता बृहस्पतिः शतायुषा हविषाः अर्षमेनम् आहा अर्षमवेदन्त्वा पुनरागाः पुनर्नवः सर्वाङ्गा सर्वन्ते चक्षुः सर्वमायुश्च ते विदम् ब्रह्मणाग्निः संविदानो रक्षोः बाधतामीतः अमीवायस्ते गर्भं दुर्नामायोनिमाशये यस्ते गर्भममीव दुर्नामायोनिमाशये अग्निष्टं ब्रह्मणा सह निष्क्रव्यादमनीनशत यस्ते हन्ते पतयन्तं निषत्स्नुं यः सरीसृपं जातं यस्ते जिघांसते तमेतो नाशयामसे यस्त ऊरो विहरत्यन्तरादम्पतेशये योनियो अन्तरारेढेतमेतो नाशयामसे यस्त्वाभ्राता पतिर्भूत्वा जारो भूत्वा निपद्यते प्रजाञ्यस्ते जिघांसते तमेतो नाशयामसे यस्त्वा स्वप्ने तमसा मोहयित्वा निपद्यते प्रजाञ्यस्ते जिघांसते तमेतो नाशयामसे अक्षेभ्यान्तेनासेकाभ्यां कर्णाभ्याञ्छुबुकादधे यक्ष्मं शीर्षण्यं मस्तिष्काज्जिह्वाया विबृहामि ते ग्रीवाभ्यस्त उष्णिहाभ्यः केकासाभ्यो अनोक्यात यक्ष्मं दोषण्या आमंसाभ्यां बाहुभ्यां विबृहामि ते हृदयात्ते परे क्लोम्नो हले एक्ष्णात् पार्श्वाभ्यां यक्ष्मं मतस्नाभ्यां प्लेह्नो यक्नस्ते विबृहामसे आन्त्रेभ्यस्ते गुदाभ्यो वनिष्ठो रुदरादधे यक्ष्मं कुक्षिभ्यां प्लाशयन्नाभ्या विबृहामि ते ऊरुभ्यान्ते अष्ठेवद्भ्यां पार्ष्णिभ्यां प्रपदाभ्यां यक्ष्मं भसद्या श्रोणिभ्यां भासदम्भं ससो विबृहामि ते अस्थिभ्यस्ते मज्जभ्यस्नावभ्यो धमनिभ्यः यक्ष्मं पाणिभ्या मङ्गुलिभ्यो नकेभ्यो विबृहामि ते
अङ्गे अङ्गे लोम्नि लोम्नि यस्ते पर्वणि पर्वणि यक्ष्मं त्वचस्यन्ते वयं कश्यपस्य विबर्हेणा विश्वञ्चं विबृहामसे अपे एहि मनसस्पते पाक्राम परश्चरा परो निर्वृत्या आचक्ष्वबहुधा जीवतो मनाः ॐ शान्तिः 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 हरिः ॐ